नमो नमः। सर्वेषां हार्दं स्वागतं। संस्कृत भारती पश्चिम महाराष्ट्र प्रान्तस्य गीता प्रवचन शृङ्खलायाः 17 सत्रं शृण्मः। कार्तिक मासस्य पवित्रावसरे श्रद्धातय विभाग योग ज्ञातुं वयं सर्वे समागताः। तर्हि अस्माकम् अखिल भारतीय प्रचार प्रमुखः माननीय श्री शिरीष भेडसगांवकर महोदयः अस्मान् अनुगृह्णाति। तस्मात् पूर्व गीताध्यान श्लोकेन कार्यक्रमम् आरभामहे। अहं क्षमा गाढे भगिनीं प्रार्थयामि। गीताध्यान श्लोकं गायति। नमो नमः। ओ पार्थाय प्रतिबोधितां भगवतां नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवद्गीते भवेद्वेषिणीम्। नमोऽस्तु ते व्यास विशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय स्तोत्रवैत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोत्तीर्णा खलु पाण्डवै रणनदी कैवर्तकः केशव पाराशर्यवच सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधना बोधितं लोके सज्जन षट्पदैरहरः पेपीयमानं मुदा भूयाद् भारत पंकजं कलिमल प्रध्वंसि मुखं करोति वाचाल पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दं माधवम्। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् ततो जयमुदीरयेत्। नमो नमः। धन्यवादः। धन्यवादः भगिनी, बहु उत्तमम्। अधुना अहं महोदयं सविनये प्रार्थये, कृपया सत्रस्य प्रारम्भं करोतु। नमः सर्वेभ्यः। अद्य वयं भगवद्गीतायाः 17 अध्यायस्य चिन्तनं कुर्मः। 16 अध्याये अन्ते भगवान् कथयति यत् शास्त्रविधिम् अवगत्य शास्त्रं प्रमाणं मत्वा भवान् कर्म करोतु इति अर्जुनं भगवान् बोधयति। शास्त्रविधिम् उत्सृज्य ये वर्तन्ते ते सिद्धिं न अवाप्नुवन्ति, ते सुखमपि न प्राप्नुवन्ति। अतः शास्त्रं प्रमाणं मननीयम्। शास्त्रानुसारं
अस्माकं व्यवहारः करणीयः, साधना करणीया इति भगवतः कथनं। शास्त्रं तु ये ऋषयः मुनयः ये स्वयं परां गतिं प्राप्तवन्तः, ईश्वरं प्राप्तवन्तः, तेषां मुखात् यद् आगतं, तेषाम् अनुभवेन यत् प्राप्तं तत् शास्त्रं भवति। अतः अन्यजनैः तेषाम् एव मार्गः अनुसरणीयः इति तु सरलम्। परन्तु ये शास्त्रविधिं न जानन्ति तेषां किम् इति अर्जुनस्य मनसि प्रश्नः आया। शास्त्रविधिं सर्वे अवगन्तुं न शक्नुवन्ति, यतोहि शास्त्राध्ययनं कर्तुं तादृशः समर्थः गुरुः आवश्यकः, अनुकूला परिस्थितिः अपि आवश्यकी। एतत् सर्वं सर्वैः प्राप्तुं न शक्यते। कलियुगे तु इतोपि अधिकं दुष्करम्। अतः एषः अर्जुनस्य प्रश्नः तु केवलम् अर्जुनः तत्र निमित्तभूतः। अस्माकं सर्वेषां कृते एषः प्रश्नः अस्ति। ये शास्त्रविधिं न अवगच्छन्ति परन्तु येषां श्रद्धा अस्ति, ये श्रद्धया साधनां कुर्वन्ति, भगवतः पूजनं कुर्वन्ति, यजनं कुर्वन्ति, परन्तु शास्त्रानुसारं भवति वा इति कदाचित् शङ्का भवति, प्रश्नः। अतः श्रद्धा वर्तते, श्रद्धया कुर्वन्ति। श्रद्धा इत्युक्ते विश्वासः। ईश्वरः अस्ति इति विश्वासेन कार्यं, तादृशी दृढा श्रद्धा भवति। परन्तु ते शास्त्रविधिं न जानन्ति, तेषां श्रद्धा कीदृशी भवेत्, तेषां का गति इति अर्जुनस्य प्रश्नः। भगवान् एतत् सर्वम् अधुना अग्रे तस्य विवरणं कृत्वा या शंका अस्ति अर्जुनस्य, यः प्रश्नः अस्ति, तस्य सम्यक् विच्छेदनं कृत्वा अस्माकं पुरतः स्थापयति। सः वदति, एषा या श्रद्धा अस्ति सा त्रिविधा भवति। त्रिविधा भवति श्रद्धा, दैहिनां या स्वभावजा, सात्विकी राजसी चैव तामसी तां शृणु। ये दैहिनाः सन्ति, प्राणिनः सन्ति, मनुष्याः सन्ति, तेषां स्वभावतः उत्पन्न, तेषां स्वस्य भावा इत्युक्ते स्वस्य उत्पत्ति, भवनं, स्वस्य भवनं, तदा एव या जायते सा एषा श्रद्धा, स्वभावेन उत्पन्ना श्रद्धा। स्वभावतः कदाचित् परिस्थितिकारणेन श्रद्धा भवति, कदाचित् आप्तवचनं श्रुत्वा श्रद्धा भवति, परन्तु एषा तु स्वभावजा श्रद्धा अस्ति। तां श्रद्धां भगवान् त्रिविधा तस्याः विभाजनं करोति। कीदृशी भवति? सात्विकी भवति, राजसी भवति, तथा च केषाञ्चन तामसी भवति। एषा श्रद्धा सत्वानुरूपा सर्वस्य श्रद्धा भवति भारत। सत्वानुरूपा, सत्व इत्युक्ते अत्र अन्तःकरणं, मनः।
अतः यथा अंतःकरणं भवति, मनः भवति, बुद्धिः भवति, तदनुगुणमेव श्रद्धा। मनुष्यः श्रद्धामयः एव भवति, मनः एव मनुष्याणाम् इति अस्ति खलु। अतः यथा मनः भवति, मनसि याः धारणाः भवन्ति, तथा मनुष्यः भवति। यथा तस्य अंतःकरणं तथैव तस्य व्यक्तित्वं भवति। मनुष्यः तदनुगुणमेव व्यवहरति खलु। अतः श्रद्धामयो अयं पुरुषः श्रद्धामयः भवति। यो यत् श्रद्धस एव सः, यथा तस्य श्रद्धा तथैव सः। अतः श्रद्धानुरूपा अथवा सत्वानुरूपा अंतःकरणानुरूपा श्रद्धा भवति। यथा श्रद्धा भवति तथा मनुष्यः भवति। अतः यद् एतत् यथार्थं सत्यं भगवान् आरम्भे उक्तवान्। परन्तु एषा श्रद्धा कथम् अवगन्तव्या, कस्य सात्विकी अस्ति, कस्य राजसी वर्तते, कस्य तामसी भवति, एतत् विभाजनं कथम् अवगन्तव्यम्? तदर्थं भगवान् सूचयति, चिह्नं सूचयति। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्च, प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। जनः कस्य पूजां करोति तद्यदि वयं जानीमः तर्हि तस्य व्यक्तित्वं कथं भवति, तस्य श्रद्धा कीदृशी भवति तद् ज्ञायते। ये सात्विकाः सन्ति ते देवान् यजन्ते, ये राजसाः सन्ति ते यक्षाणाम् अथवा राक्षसानां पूजां कुर्वन्ति। परन्तु ये तामसाः सन्ति ते प्रेतानाम् अथवा भूतगणानां पूजां कुर्वन्ति। वयं पश्यामः प्रत्येकं जनस्य यथा रुचिः तथा तस्य देवः भवति। ये रामं पूजयन्ति, कृष्णं पूजयन्ति, तेषां स्वभावः कीदृशः भवेत् तादृशः एव। अथवा ये कुबेरं पूजयन्ति, राक्षसान् पूजयन्ति, यक्षः इत्युक्ते ये धनिकाः, ये धनवन्तः, कुबेरः तु यक्षः। अथवा राक्षसाः येषां शारीरिकं बलम् अधिकम् अस्ति, तादृशाः प्रचण्डं कार्यं ये कुर्वन्ति। रावणः राक्षसः, किमर्थं? तस्य स्वभावः तादृशः। परन्तु तस्य अग्रजः कुबेरः यक्षः। अतः येषां तादृशः स्वभावः, येषां तादृशी रुचिः, ते राजसाः यक्ष रक्षांसि पूजयन्ति। पुनः अन्ये अपि केचन सन्ति ये प्रेतान् पूजयन्ति अथवा भूतान् पूजयन्ति। तेषां भावः आसुरभावः भवति। तादृशीं ते एतादृशं पूजनं कुर्वन्ति, तादृशीं क्रूर अथवा कस्यचित् विनाशं कर्तुं ते उद्युक्ताः भवन्ति। अतः तेषां देवाः अपि तादृशाः एव, प्रेतान् भूतगणांश्च तादृशान् ते इति तामसः। अतः भगवान् अत्र चिह्नं सूचयति यत् केन प्रकारेण जीवस्य वा मनुष्यस्य श्रद्धां वयम् अवगन्तुं शक्नुमः। तेषां स्वभावजा
या श्रद्धा वर्तते सा कीदृशी अस्ति सात्विकी अस्ति राजसी अस्ति वा तामसी अस्ति इति वयं ज्ञातुं शक्नुमः। अधुना ये तामसाः जनाः सन्ति, ये प्रेतान् भूतगणान् पूजयन्ति, ते तु शास्त्रं कथयति यत् यदि भवन्तः उन्नतिम् इच्छन्ति तर्हि सात्विकाः एव भवन्तु। अतः एते तामसः असुरभावः येषां वर्तते ते अशास्त्रविहितं घोरं तप्यन्ते ये तपोजनाः दम्भाहंकार संयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसा मां चैवान्त शरीरस्थं तान् विद्या सुरनिश्चयान्। आसुरनिश्चय तान् विद्धि, तान् भवान् जानातु, विद्धि, अवगच्छतु। एते कथं सन्ति तर्हि एते दम्भाहंकार संयुक्ता कामराग बलान्विता। दम्भ, अहम यथा नास्मि तथा दर्शयितुं यदा अहं प्रयत्नं करोमि तर्हि सः मम दम्भः भवति। अहं वस्तुतः सात्विकः नास्मि, परन्तु अहम् एतादृशं वेषं करोमि, सात्विक जनानां सदृशम् अहं वेषं करोमि। अहमेवं दर्शयामि अहं सज्जनः अस्मि, अहं भक्तः अस्मि, परन्तु मम मनः, मम आन्तरिकी भावना तु तादृशी नास्ति। एषः मम दम्भः, पुनः अहङ्कारः, दम्भाहंकार संयुक्ता, ये दम्भेन युक्ता, अहंकारेण मत्ता, येषाम् अहङ्कारः ते अहम् एव यद् वदामि तत् सत्यम्। षोडश अध्याये अहङ्कारस्य वर्णनं वयं दृष्टवन्तः। अतः तादृशाः ये जनाः अथवा कामरागबलान्विताः, ये येषां कामनाः अत्यन्तं तीव्राः सन्ति, आसक्ताः जनाः, बाह्य ऐन्द्रिय सुखेषु ये आसक्ताः, तादृशाः एतादृशाः ये जनाः सन्ति ते अशास्त्रविहितं घोरं तप्यन्ते। ते शास्त्रानुसारं तपः न कुर्वन्ति, सात्विकं तपः न कुर्वन्ति, ते अशास्त्रविहितं तपं। पुनः ते स्वशरीरमपि पीडयन्ति। तादृशाः जनाः सन्ति ये स्वशरीरं पीडयन्ति, एकपादे तिष्ठन्ति, शीतलजले आदिनम् आरात्रिं तिष्ठन्ति, अथवा सूर्यं प्रति पश्यन्तः भवन्ति, अथवा स्वशरीरं कीलेन पीडयन्ति, अथवा अग्निना ज्वालयन्ति, एवं भिन्न भिन्न प्रकारेण तादृशं स्वशरीरं पीडयन्ति। तेन एव तपः भवति, तेन एव ईश्वरः प्रसन्नः भवेत् इति एतादृशी तेषां भावना। कर्षयन्तः शरीरस्थं भूतग्रामम् अचेतसा। तर्हि एतादृशं ये कुर्वन्ति ते स्वशरीरमपि पीडयन्ति, पुनः शरीरे अन्तःकरणे स्थितः बुद्धेः परं यः वर्तते तं माम् आत्मानम् एव ते पीडयन्ति, मामपि पीडयन्ति। तर्हि एतादृशः येषां स्वभावः ते कीदृशः तर्हि असुरनिश्चयान्, ते असुराः, ते तामसाः जनाः। अत्र एतादृशं सात्विकं राजसं तथा तामसम् एवं वर्गीकरणं कृत्वा भगवान् एतत् दर्शयति यत् अस्माभिः कीदृशं भवितव्यम्। साधकैः यदि आत्मपरीक्षणं क्रियते तर्हि मम मनसि ये एतादृशाः आसुरभावाः सन्ति तासां निराकरणं भवेत्।
शनै शनै राजसिक भावेषु मम परिवर्तनं भवेत्। ततोपि अग्रे सात्विक भावः एव मम मनसि जागृतः भवेयुः। राजसिक भावः वा तामसिक भावः वा एतादृशाणां नाशं कृत्वा सात्विक भावैः, शुद्ध सात्विक भावैः यदा मम अंतःकरणं पूर्णं भवति तदा एव भगवतः साक्षात् दर्शनं तत्र भवितुमर्हति। अतः एतादृशः शुद्ध सात्विक भावः कीदृशः भवति, वस्तुतः तद् बोधयितुं भगवान् एतत् सर्वं वर्णनं कुर्वन् अस्ति। अतः सः आसुर भावानां, राक्षसीय अथवा तामसिक भावानां वर्णनं तत्र करोति। तेन यथा सः यथा देवानां भिन्न भिन्न देवानां पूजनं कथं भवति तथैव इतोपि सरलं चिह्नं सः अग्रे सूचयति यत् एवम् आहार विषये अथवा एतादृशः जनाः ये अन्नं गृह्णन्ति तेषाम् आहारम् अवगत्य तेषां कीदृशः भावः, तेषां कीदृशी श्रद्धा तां वयम् अवगन्तुं शक्नुमः। ते कीदृशं यज्ञं कुर्वन्ति, कीदृशं दानं कुर्वन्ति, तद् दृष्ट्वा वयं तेषां स्वभावम् अवगन्तुं शक्नुमः, तेषाम् अन्तःकरणम् अवगन्तुं शक्नुमः। एतत् सर्वम् आत्मपरीक्षणात् आत्मोन्नति भवेत्, तदर्थम् एतादृशं सर्वं वर्णनम्। अतः एषः आत्मपरीक्षणार्थं 17 अध्यायः अत्यन्तं लाभाय अस्ति। अतः आहार विषये, आहारः कीदृशः भवेत्, कीदृशः भवति सात्विकजनानाम् आयुस्सत्त्वबलारोग्य सुख प्रीति विवर्धना रस्या स्निग्धा स्थिरा हृद्या आहारा सात्विक प्रिया। ये सात्विक प्रियाः जनाः सन्ति, वस्तुतः तेषां वर्णनमस्ति। अतः तेषाम् आहारः कथं भवति तर्हि आयुस्सत्त्वबलारोग्य सुख प्रीति विवर्धना, येन आरोग्यार्थं यद् अन्नम् उत्तमम् अथवा ये सुखं ददाति, प्रीतिं वर्धयति, अथवा ते कथं भवति, रसपूर्णं भवति, स्नेहपूर्णं भवति, स्थिरं भवति। स्थिरं भवति इत्युक्ते शरीरे तेन एका चाञ्चल्यं नश्यति, स्थैर्यं लभ्यते, पुनः हृद्यम् आनन्ददायकं भवति। एतादृशाः आहारः सात्विकजनानां प्रियः। राजसिकजनानाम् आहारः तर्हि ये अत्यन्तं कटु खादन्ति, अत्यन्तिकं लावणिकम् इच्छन्ति, कट्वं लवणात्युष्ण तीक्ष्ण रुक्ष विदाय, अत्यन्तं कटु इच्छन्ति, अत्यन्तम् आम्लं, यत्र अत्यन्तिकता वर्तते। कटु कटु इत्युक्ते वयम् अवगच्छामः, मरीचिका कटु भवति, तिक्तम् इत्युक्ते कारवेलं तिक्तं भवति। तर्हि कटु, आम्लं, लावणिकम्, उष्णं, तीक्ष्णम्, अत्यन्तम् उग्रं, पुनः रुक्षं, यत्र शुष्कता वर्तते तादृशं, पुनः विदाहिनं, ये शरीरं दहति, ज्वलनं भवति। ये मुखे एकं कवलं स्वीकुर्मः तर्हि नासिकायाः नेत्रयोः अश्रुधाराः स्रवन्ति, तादृशं केषाञ्चन अतीव रोचकं भवति। ते आनन्देन एतादृशं प्रयत्नपूर्वकं ते एतादृशम् अन्नं खादन्ति, ते स्वयमपि तेन दुःखमपि एव प्राप्नुवन्ति। एतादृशं खादन्ति तर्हि अग्रिमदिने प्रातःकाले कष्टं भवति एव, दुःखशोकामयप्रदाः। एतादृशं यत् अन्नं दुःखं ददाति, परन्तु राजसिकाः जनाः एतादृशम् अन्नं
खादन्ति तेभ्यः तथैव रोचते। तामसिकजनानां कृते तु इतोपि दुःखकरम् अन्नं। यातयामं गतरसं पूति पर्युषितं चेत् यातयामम् इत्युक्ते यातः इत्युक्ते प्रहरत्रयः। तर्हि यामः इत्युक्ते अतः यद् अन्नं पक्वं प्रहरत्रयात् जातं। ये पूर्वमेव यत् पक्वं कृतमस्ति, गतरसं यस्य रसः शुष्कः जातः अस्ति, पूति पर्युषितं दुर्गन्धं यतः दुर्गन्धम् आगच्छन् अस्ति, दुर्गन्धः आगच्छन् अस्ति, अथवा पर्युषितं यत्र पूर्वदिने यत् पक्वं तादृशम् एतादृशम् अथवा उच्छिष्टम् अन्येन केनचित् भुक्तं तादृशम् अवशिष्टम् अन्नं केचन जनाः एकायामेव स्थालिकां जनाः भोजनं कुर्वन्ति, तद् उच्छिष्टमेव भवति। तर्हि एतादृशम् अनारोग्यकारकं चामेद्यं तामसप्रियं भोजनम् एतादृशं भवति। अतः सात्विकजनानाम् अन्नं कीदृशं भवति? ये राजसिक आहारः का, तामसिक भोजनं कथम्, एतत् अस्माकं भगवान् वर्गीकरणं कृत्वा तस्य अग्रे स्थापयति। तेन वयम् अवगच्छामः मह्यं किं रोचते, कीदृशं मम भवेत्, अतः मया कथं प्रयत्नः करणीयः तद् अवगन्तुं शनैः शनैः मम भावः सात्विकभावः भवेत्। एतदर्थं मया प्रयत्नः करणीयः। एतद् बोधयितुम् एव एतत् सर्वं वर्णनं भगवान् कुर्वन् अस्ति। यज्ञस्य वर्णनमपि तादृशमेव। अफलाकाङ्क्षिभिर्यज्ञो विधिद्रष्टो य युज्यते यष्टव्यं मेवेति मन समाधाय स सात्विकः। सात्विकयज्ञः कः? भिन्न भिन्न यज्ञानां वर्णनं वयं पूर्वं चतुर्थे अध्याये वयं दृष्टवन्तः। परन्तु अत्र सात्विकयज्ञः कः, राजसिकयज्ञः कः, तामसिकयज्ञः कः इति भगवान् कथयति। तर्हि यत्र अफलाकाङ्क्षिभिः, फलं ये न इच्छन्ति, फलं मनसि निधाय ये यज्ञं न कुर्वन्ति। किमर्थं कुर्वन्ति? तर्हि कर्तव्यभावनया मया यज्ञः करणीयः इति मम कर्तव्यं, तदर्थमेव ये कुर्वन्ति। पुनः विधिद्रष्टो सर्वनियमान् पालयन्ति। यज्ञस्य केचन नियमाः भवन्ति, अतः शास्त्रोक्ताः ये नियमाः तेषां सम्यक् पालनं कृत्वा ते कुर्वन्ति। पुनः यष्टव्यम् एव इति मनः समाधाय। किमर्थं करणीयः? तर्हि मम मनः तेन मनसः समाधानं भवेत्, मनः समाहितं भवेत्, तदर्थम् एषः यज्ञः करणीयः इति एव येषां भावः मनसि भवति। तेन कारणेन फलाकाङ्क्षा मनसि न भवति। कर्तव्यभावनया अहम् एतत् यज्ञं कुर्वन् अस्मि, तादृशः येषां भावः, सः यज्ञः साक्षात् यज्ञकुण्डे आहुतिं दत्वा तादृशः यज्ञः भवेत्, अथवा स्वकर्मरूपः यज्ञः भवेत्, स्वाध्याय ज्ञानयज्ञः भवेत्, यः कोऽपि यज्ञः भवेत्, परन्तु मनसि कीदृशः भावः तदनुगुणं सः सात्विकः वा राजसिकः वा तामसिकः वा इति निश्चितं भवति। राजसिकः कीदृशः? अभिसन्धाय तु फलं दम्भार्थमपि चैव युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्। अभिसन्धाय तु फलं, फलम् उद्दिश्य, फलं मनसि निधाय। मम दशरथेन पुत्रकामेष्टि यज्ञः, फलं मनसि निधाय यज्ञः कृतः, तर्हि सा राजसः।
राजसिकः यज्ञः दम्भार्थं मम वैभवं दर्शयितुम् अहं कीदृशः धार्मिकः अस्मि एतादृशं समाजाय दर्शयितुं यज्ञः कृतः स राजसिकः यज्ञः। तामसिकः विधिहीनम् असृष्टान्नं मंत्रहीनम् अदक्षिणम् श्रद्धा विरहितम्। यत्र श्रद्धा नास्ति केवलं जनान् दर्शयितुम् एव परन्तु तदपि विधिहीनं नियमानां पालनं तत्र नास्ति कथमपि क्रियते। असृष्टान्नम् अन्नदानं नास्ति जनेभ्यः तत्र अन्नदानं न भवति। मन्त्रहीनं तत्र सम्यक् शास्त्रानुसारं मन्त्रगायनम् अपि न। अदक्षिणं ये यज्ञं कुर्वन्ति पुरोहिताः तेभ्यः अपि किमपि न दीयते। एतादृशः यः यज्ञः यत्र यज्ञकर्तुः श्रद्धा एव नास्ति स तामसः यज्ञः। तर्हि एवं यज्ञस्य अपि वर्गीकरणम् अत्र दृश्यते येन कीदृशः यज्ञः अस्माकं भवेत् कथम् अस्माभिः यज्ञः करणीयः तेन वयम् अवगन्तुं शक्नुमः। अस्माकं मनोभावः येन शुद्धः भवेत् भाव संशुद्धिः भवेत् तर्हि तदर्थं कथं प्रयत्नः करणीयः तस्य चिह्नं तस्य मार्गं वयम् अत्र द्रष्टुं शक्नुमः। अधुना तपः विषये तपसः वर्गीकरणमपि अत्र भगवान् करोति। यत् राजस सात्विकं तपः किं राजसिकं तपः किं तामसिकं तपः किं तस्मात् पूर्वं शारीरं वाङ्मयं तथा मानसिकं तपः तत् कीदृशं भवति तस्य आरम्भे वर्णनं कृत्वा अनन्तरं तपसः अपि वर्गीकरणम् एवं वयं पश्यामः। देवद्विज गुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। स्पष्टमस्ति यत्र देवद्विज गुरुप्राज्ञ पूजनं देवपूजनं द्विजानाम् इत्युक्ते ये साधकाः सन्ति ये ईश्वर प्राप्त्यर्थं प्रयत्नरताः सन्ति तेषां गुरोः पुनः ये प्राज्ञाः ये विद्वज्जनाः सन्ति ये ऋषयः सन्ति मुनयः सन्ति तेषां यत्र पूजनं भवति। शौचम् आर्जवं शौचं शौचं शुचित्वं बाह्यशुचित्वम् आन्तरिकं शुचित्वं बाह्यशुचिता अपि भवेत् अंतःकरणम् अपि शुचिर्भूतं भवेत् तादृशं। पुनः आर्जवं सरलता व्यवहारे सरल मनसि सरलता भवति तर्हि शरीरे अपि सरलता भवति। अतः अस्माकं शारीरिकव्यवहारः अपि सर्वैः सह तत्र किञ्चिदपि ईषदपि वक्रता न भवेत्। केनापि सह अस्माकं भावः सरलः भवेत् तर्हि तादृशी सरलता यत्र वर्तते तत् ब्रह्मचर्यम् इत्युक्ते ईश्वरे एव अस्माकं मनः सर्वदा भवेत्। ईश्वरस्य एव अनुसन्धानं परब्रह्मणा एव अनुसन्धानं यत्र भवति तद् ब्रह्मचर्य। आरम्भे शिक्षणसमये यदा वयं शिक्षणं प्राप्नुमः अनन्तरं वानप्रस्थाश्रमे जनानां यदा
ईश्वरस्य नित्यम् अनुसंधानं भवति, ईश्वरे एव तस्य चरणं भवति, तद् ब्रह्मचर्यम्। अहिंसा शारीरिक शरीर द्वारा मनसा वाचा कस्यापि हिंसा न भवेत्, कस्यापि पीडनं भवेत्, केनापि प्रकारेण पीडनं न भवेत्, तादृश अहिंसा। एतत् सर्वं शारीरं तपः। यदि वयं किञ्चित् मनसि परीक्षणं कुर्मः, आत्मचिन्तनं कुर्मः, तर्हि तेन वयम् अवगन्तुं शक्नुमः वयं कुत्र स्मः इति। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। वाण्याः तपः कीदृशं? तर्हि अनुद्वेगकरं वाक्यं, मम वचनेन कस्यापि उद्वेगः न भवेत्, क्लेशः न भवेत्। सत्यं, सत्यवचनं, प्रियहितं, प्रियकरं तथैव हितकरं। वयं प्रसिद्धं तु जानीमः यद् सत्यं ब्रूयात् प्रियं ब्रूयात्, न ब्रूयात् सत्यमप्रियं, प्रियं च नानृतं ब्रूयात्, एष धर्मो सनातनः। तर्हि एतादृशं यस्य वचनं भवति, स्वाध्यायाभ्यसनं चैव, स्वाध्यायः तस्य रूढार्थः वेद वेदोपनिषदाम् अध्ययनं, तस्य आवृत्तिः इति स्वाध्यायः इति कथ्यते। स्व आत्मचिन्तनं, स्वस्य परीक्षणं। तर्हि स्वस्य अध्ययनं कुर्मः, सापि स्वाध्यायः आहे। तर्हि स्वाभ्यसनं वाङ्मय तपः भवति। मनप्रसाद सौम्यत्वं, मौनम् आत्मविनिग्रहः, भाव संशुद्धिरित्येतत् तपो मानसं। मानसतपः, मनप्रसाद, मनः प्रसन्नं भवेत्, सर्वदा मनः प्रसन्नं भवेत्। बहिर् किमपि भवेत्, अनुकूलं भवेत् वा प्रतिकूलं भवेत्, परन्तु मम मनः सर्वदा प्रसन्नं भवति। एतादृशः अभ्यासः महत् प्रयत्नसाध्यः। मनःप्रसाद सौम्यत्वं, मनः कदापि उग्ररूपं तत्र न भवेत्, मनः चेतसः वृत्ति कदापि एतादृशी उग्रा न भवेत्, सर्वदा सौम्यवृत्ति, सौम्यत्वं, मौनं। निरन्तरं मनः तु किमपि किमपि जल्पति एव, परन्तु शनैः शनैः मनः, यदि वयं भगवत् नामस्मरणं तस्य अभ्यासं कुर्मः, तर्हि शनैः शनैः मनः किञ्चित् नियतं भवति। शनैः शनैः अनन्तरं तेन मौनाभ्यासः अपि भवति। अतः मौनम् आत्मविनिग्रहः, स्वस्य नियन्त्रणं, व्यवहारस्य, स्वव्यवहारस्य नियन्त्रणम्, आत्मविनिग्रहः, भावसंशुद्धिः। अस्माकं मनसि ये भावाः आगच्छन्ति, उद्भवन्ति, भिन्न भिन्न वृत्तयः तु निरन्तरं भवन्ति एव। अतः चित्तवृत्तीनां शोधनं, येन सात्विकवृत्तयः एव मनसि निरन्तरं भवेत्, तादृशः प्रयासः। यदि मनसि क्रोधवा भावना वा कामवासना, काम क्रोध लोभ मोह मद मत्सर, एतादृशाः ये अस्माकं शत्रवः एव भवन्ति। काम विद्धेन मिह वैरिणम् इति भगवान् तृतीय अध्याये कथयति। तर्हि एते सर्वे ये शत्रवः सन्ति, एतेषां मनसः निराकरणं करणीयम्। तत्र तु भगवता कथितमस्ति एव, जयि शत्रुं महाबाहो, एतान् भवान् मारयतु। एते शत्रवः एव, कामैष रोगैः क्रोधैष। अतः एतेषां हननं कृत्वा
स्वचित्तं शुद्धं वयं कुर्मः तेन भाव संशुद्धि लभ्यते। तर्हि भाव संशुद्धिरित्येतत् तपो मानस एतत् मानसतम्। एवं तपसः भिन्न भिन्न प्रकारः तान् उक्त्वा अधुना भगवान् सात्विक तपः किं, राजसिक तपः किं, मानस तामसिक तपः किं तत् कथयति। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकांक्षिभिर्युक्तै सात्विकं परिचक्षते। अफलाकांक्षी तत्तपः एव सात्विकं यत्र यत् निष्काम भावनया तत्र काचित् फलाकांक्षा न भवति। अतः एतादृशं यत् तपः तत् सात्विकम् इति भवति। अनन्तरं राजसिकं सत्कारमान पूजार्थं तपो दम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलम अध्रुवम्। सत्कारमान सत्कारः भवेत् मम, सर्वे मम सम्माननं कुर्युः, मम पूजां कुर्युः। एवं मनसि दम्भं धारयित्वा यत् तपः क्रियते यत् तत् कथं भवति, चलं भवति। चलम् इत्युक्ते क्षणिकं भवति, तत् अध्रुवं, तत् स्थिरं तु न भवति एव। अतः तादृशं यत् तपः तद् राजसं तपः। तथैव तामसतपः मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं। मूढग्राहेण आत्मनः मूर्खतया मूढतया यत् क्रियते, पुनः आत्मनः पीडां दातुं स्व आत्मानं यत् पीडयति तादृशं, पुनः परस्योत्सादनार्थम् अन्येषामपि विनाशं कर्तुं यद् उद्युक्तं भवति तादृशं तपः तत् तामसतपः। एवं तपसः अपि वर्गीकरणम् अत्र भगवता क्रियते। अनन्तरं दानस्य, दानं सात्विकं दानं किं, राजसिकं तामसिकं दानं किं, दातव्यमिति यद्दानं दीयते नृपकारिणे देशे काले च पात्रे च तद्दानं सात्विकम्। देशे योग्य देशे योग्य काले यदि दानं दीयते तर्हि यः याचकः भवति तस्य लाभाय। परन्तु यदा कालः गच्छति अनन्तरं दीयते तस्य कष्टं तु वर्धते एव, तस्य लाभः न भवति। अतः योग्यकाले अपि भवेत्, योग्यदेशे अपि भवेत्, सत्पात्रे भवेत्। कस्मै दानं करणीयम्? अतः योग्यजनाय दातव्यं। पुनः अनुपकारिणे, सः दाता यः स्वीकर्ता वर्तते सः मम अनन्तरं साहाय्यं कुर्यात्, मह्यम् उपकारं कुर्यात् इति भावं मनसि निधाय यदि क्रियते तर्हि तत् सात्विकं दानम्। अतः सात्विकं दानं तदेव यत्र कापि अपेक्षा न, निरपेक्षतया यद् दानं दीयते तद् दानं सात्विकं भवति। मनसि प्रत्युपकारः तद् मनसि निधाय यदि क्रियते तर्हि तत् राजसिकं दानं भवति। अतः यत्तु प्रत्युपकारः फलम् उद्दिश्य वा अहं ददामि तस्य एतादृशं फलं ददामि, एतदर्थम् एव अहं ददामि तत्र मम एषः लाभः भवति। एतादृशः भावः यदि भवति, पुनः आनन्देन न दीयते, परिक्लिष्टं क्लेशं मनसि निधाय तदा तादृशं यद्दानं भवति राजसं तद्दानं भवति। पुनः अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते, यत्र योग्यदेशः नास्ति, योग्यजनः नास्ति,
तद् ज्ञानम् अवमानकारकम् अवमानं कृत्वा यद् दीयते एवं जनाः वदन्ति यत् ओ मम भवते दातुं मम इच्छा नास्ति परन्तु अहं ददामि भवान् अस्मिन् समये आगता मया दातव्यमेव एतादृशं भावं मनसि धारयित्वा ये दानं कुर्वन्ति दातुः अवमाननं कृत्वा ये दानं यच्छन्ति तत् तामसज्ञानम् एवं विविध विषयाणां सात्विक राजसिक तामसिकं स्वरूपं वर्णयित्वा अत्र भगवान् श्रद्धा कीदृशी भवति सात्विकी कीदृशी राजसिकी कीदृशी तामसिकी कीदृशी एतस्य सर्वं विवरणं कृत्वा अस्माकं पुरतः उत्तमः शिक्षकः सः एव भवति यः प्रश्नस्य तथा उत्तरस्य अपि तेन एतादृशं सम्यक् विश्लेषणं कृत्वा अस्माकं पुरतः स्थापयति तर्हि यः प्रश्नकर्ता भवति सः ततः योग्यं मार्गं योग्यम् उपायं प्रश्नस्य समाधानमपि तथा प्राप्नोति एवं प्रकारेण एषः अत्यन्तं कारुणिकः अर्जुनस्य कृते यद्यपि सखा परन्तु अत्यन्तं समर्थः योग्यः गुरु यः न केवलम् अर्जुनस्य कृते परन्तु सहस्र वर्षाणि जातानि अस्माकं सर्वेषां कृते अत्यन्तं लाभाय भवति तादृशः एषः गुरु भगवान् श्रीकृष्णः अस्मान् एवं प्रकारेण अत्र जीवनस्य सुखकरः मार्गः कः सुखं प्राप्तुं कीदृशः मार्गः अस्माभिः अङ्गीकरणीयः तदत्र उपदिशति अधुना सः कथयति एतादृशं यत् सर्वं भवान् यदि कर्म करोति मम कर्म शनै शनै मम मन यद् राजसिकी या मम श्रद्धा वर्तते तामसिकी वर्तते सा शनै शनै राजसिकी भवेत् शनै शनै ततः अग्रे सात्विकी भवेत् शुद्ध सात्विकी भवेत् तेन एव मम उन्नतिः भवितुम् अर्हति परन्तु तदर्थं किं करणीयं तत्र इतोपि अग्रे सः कर्म कथं करणीयं तद्विषये अत्यन्तं सरलम् उपायं भगवान् कथयति ओम तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा ओम तत्सत् इति ब्रह्मणः एव नाम अस्ति अभिधानमस्ति निर्देशः अस्ति परब्रह्मणः यः परमात्मा यः सर्वगतः अस्ति सर्वत्र वर्तते यः नित्य शुद्ध बुद्ध मुक्त स्वयं प्रकाशः तादृशः अस्ति सहजतया न दृश्यते न अनुभूयते परन्तु तस्य एव अस्तित्वेन सर्वं जगत् अत्र निर्मितमस्ति इति वयम् अनुभवामः सः परमात्मा ततः तस्य ओम तत्सत् इति शब्दैः इति अनेन प्रकारेण तस्य उल्लेखः कृतः अस्ति ततः एव ब्राह्मणाः वेदाः यज्ञाः अपि पुरा निर्मिताः पुरा ओम तत्सत् इति निर्देशः ब्रह्मणः अस्ति परब्रह्मणः अस्ति तत् परब्रह्मणः एव तेन एव एतेषां निर्माणं जातं तेषां ब्राह्मणानां ये ब्रह्म जानन्ति ये एतत् परमात्मस्वरूपं जानन्ति वयं प्रथम अध्याय द्वितीय अध्याये अपि दृष्टवन्तः आरम्भे एव साङ्ख्ययोगस्य विवरणे एतदस्ति अन्तवन्तै मे देह नित्यस्योक्ता शरीरिण अनाशिनो प्रमेयस्य
सः अप्रमेयः अनाशिनः, सः कूटस्थः सर्वव्यापी इति भिन्न भिन्न प्रकारेण तस्य वर्णनं वयं भिन्न भिन्न अध्यायेषु पठितवन्तः। सः तादृशः यः परमात्मा, तस्य एवं प्रकारेण ओम तत्सत् इति प्रकारेण निर्देशः अस्ति, तस्य उल्लेखः अस्ति, तस्य अविधानम् अस्ति। तथा एव तेन एव ये ब्रह्म जानन्ति तादृशाः ब्राह्मणाः, वेदाः, यज्ञाः, एतेषां सर्वेषां निर्माणं जातम् इति भगवान् कथयति। अनन्तरम् ओम तत्सत् इति पदस्य स इतोपि विवरणं करोति। तस्मादोम इत्युदाहृत्य यज्ञदान तपक्रियाः प्रवर्तन्ते विधानोक्ता सततं ब्रह्मवादिनः। एते ब्रह्मवादिनः सन्ति, ये ब्रह्म जानन्ति, तेषां कीदृशः व्यवहारः? ते ओम इति उक्त्वा यज्ञदान तपक्रियाः कुर्वन्ति। एते ब्रह्मवादिनः, ये ब्रह्म जानन्ति, ते ब्रह्मवादिनः, तेषां क्रियाः काः भवन्ति? तर्हि ते यज्ञं कुर्वन्ति, दानं कुर्वन्ति, तपः कुर्वन्ति। तस्य विवरणं पूर्वम् अस्मिन् अध्याये कृतमस्ति एव। अतः ते एतादृशाः क्रियाः कुर्वन्ति। कथं कुर्वन्ति? ओम इत्युदाहृत्य, ओम इति उक्त्वा, ओम इति उच्चार्य। अतः ओम इति उच्चारणेन एते पुरुषाः यज्ञदान तपक्रियाः कुर्वन्ति। पुनः तत् तत् इति पदस्य तदत्यनभिसन्धाय फलं यज्ञ तपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षमाकाङ्क्षिभिः। तर्हि तत् इति अनभिसन्धाय फलं यज्ञ तपक्रियाः दानक्रियाश्च विविध मोक्षकाङ्क्षिणः ये सन्ति, ये मोक्षम् इच्छन्ति, ते तत् इति उक्त्वा तपः यज्ञ तपः क्रियाः दानक्रियाः एवं विविधाः क्रियाः तैः क्रियन्ते, ते कुर्वन्ति। पुनः सत् इति कथं? सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते। सद्भावे साधुभावे च सत् इति पदेन या भावः अस्ति सः भावः सद्भाव सद् साधुभावः। तत्र तेन सद् इति एतत् प्रयुज्यते। सत् इति पदेन तत् सद्भावः इति सूचितः भवति। प्रशस्ते कर्मणि तथा सत् शब्द पार्थयुज्यते। अतः यानि कर्माणि उत्तमानि कर्माणि सन्ति, प्रशस्तानि कर्माणि सन्ति, तर्हि तेषु कर्मसु सत् शब्दः इति अत्र युज्यते। अतः ओम तत्सत् इति वयं यदा वदामः तदा यज्ञे तपसि दाने च स्थितिः सद् इति चोच्यते। कर्म चैव तदर्थीयं सदित्येवाभिधीयते। अतः सत् इति पदं यदस्ति तद् यज्ञे तपसि दाने या स्थितिः, तत् सत् इति पदेन सा स्थितिः अपि सूचिता भवति। पुनः तदर्थीयं यत् कर्म करणीयं तदपि सद् इति एव अभिधीयते। तत् कर्म अपि सद् इति मन्यते। अतः एतद् यदि वयं सद् इति स्वरूपम् अवगच्छामः, सत् इति पदेन किं किं बुध्यते? पुनः अत्र असद् इति पदमपि सूचितमस्ति। तेन कः अर्थः भवति? अश्रद्धया हुतं दत्तं तपः तप्तं कृतं च यद् असद् इत्युच्यते। असद् इति यदि वयं किमपि वदामः तर्हि यत् अश्रद्धया हुतं दत्तं, यदि अश्रद्धया यद् हुतमस्ति, दत्तमस्ति किमपि, अथवा तपः इति तप्तमस्ति, यदि कृतं किमपि या क्रिया भवति सा कीदृशी भवति? सा न च प्रेत्य नो इह
सा इह अस्मिन् जगति अपि इह लोके अपि परलोके अपि प्रेत्य मृत्योः अनन्तरं देहस्य देहः शान्तः भवेत् तदनन्तरं तद् असद् इत्युच्यते, तद् असत् एव भवति। अतः तादृशं कर्म अस्माभिः न करणीयं यत् सत् इति पदेन यदुच्यते, सद्भावे साधुभावे यद्भवति तादृशं कर्म। अतः प्रत्येकं कर्मारम्भे यदि ओम तत्सत् इति वयम् उच्चारणं कुर्मः तर्हि तत् कर्म एवं प्रकारेण अस्मान् परम गतिं प्रति नयति। तेन कर्मणा एव परां गतिं नयते, ईश्वर प्राप्तिः भवति, परब्रह्मणः ज्ञानं भवति। एतादृशम् एकम् अत्यन्तं सरलम् उपायं भगवान् अत्र कथयति यत् ओम तत्सत् इति उच्चारणेन एषः मन्त्रः अस्ति। अनेन मन्त्रेण भवन्तः प्रत्येकं कर्म कुर्वन्तु, तेन भवतां सर्वेषां सर्वाणि कर्माणि यज्ञ दान तपः एतादृशं कर्म भवेत्। तेन एव अस्माकम् उन्नतिः भवेत्। अस्माकं श्रद्धा सा शनैः शनैः सात्विकी शुद्ध सात्विकी भवेत्। एतादृशम् अस्माकं जीवनस्य उन्नयनं कर्तुम् अस्माकं जीवनं ईश्वरं प्रति परमात्मानं प्रति नेतुं कथम् अस्माभिः प्रयत्नः करणीयः, तपः करणीयम् इति एतस्य अत्यन्तं सरलं मार्गदर्शनम् अस्मिन् अध्याये अस्ति। सामान्य स्थूलरूपेण एतस्य अध्ययनस्य चिन्तयनं अद्य वयं कृतवन्तः, परन्तु यदा वयं साक्षात् गीताशिक्षणकेन्द्रे प्रत्येकं पदस्य अध्ययनं कुर्मः, प्रत्येकं पदस्य विवरणं पश्यामः, तदा इतोपि एतस्य सम्यक् स्पष्टता भवितुमर्हति, अर्थः ज्ञायेत। अतः तदर्थं वयं सर्वे स्वस्वगीताशिक्षणकेन्द्रे सम्यक् प्रयत्नं कुर्मः, अध्ययनं कुर्मः। तेन एव अस्य अध्यायस्य सम्यक् चिन्तनं वयं कर्तुं शक्नुमः। अहं मन्ये एतादृशं अद्य 17 अध्यायस्य चिन्तनम् अधुना जातम्। अग्रिमे मासे प्रथम शुक्रवासरे वयम् अन्तिमम् अध्यायम् 18 अध्यायं पश्यामः। तत्र तु एतादृशं त्रयाणामपि तिसॄणामपि श्रद्धा, सात्विकी राजसी तामसिकी, एतासां श्रद्धानाम् इतोपि अधिकं विवरणम् 18 अध्याये अस्ति। वस्तुतः 18 अध्यायः संपूर्ण भगवद्गीतायाः कलशाध्यायः अस्ति। तत्र सारभूतः अध्यायः अस्ति। तस्य चिन्तनं वयम् अग्रिमे मासे करिष्यामः। धन्यवाद महोदय। महोदयस्य वाण्या वयं सर्वे धन्याः। महोदयेन श्रद्धात्रयविभागयोगं बहु सरलतया निरूपिता। भवतः विस्तृतं विवेचनं श्रुत्वा अहं धन्या अस्मि। अतः नमस्कारपूर्वकं धन्यवादान् समर्पयामि। शान्तिमन्त्रेण कार्यक्रमं समापयामः। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। धन्यवाद महोदय।